हरि ओम सत्यं सत्यं बृहद्रथमग्रं दीक्षातपो ब्रह्मा यज्ञः पृथिवीं धारयन्ति सा नो भूतस्य भव्यस्य पत्न्यं लोकं पृथिवी नः कृणोत् आसंवाधं बध्यतो मानवानां यस्य उद्वतः प्रवदः समं बहु नानावीर्या ओषधीर्या बिभर्ति पृथिवी नः प्रथताम् राध्यतान्नः यस्यां समुद्र उत सिन्धुरापो यस्यामन्नं कृष्टयः सम्बभूवुः यस्यामिदं जिन्वाति प्राणतेजत्सा नो भूमिः पूर्वपेये दधात् यस्याश्चतस्रः प्रदिशः पृथिव्या यस्यामन्नं कृष्टयः सम्बभूवुः या बिभर्ति बहुधा प्राणतेजत्सा नो भूमिर्गोष्वप्यन्ने दधात् यस्यां पूर्वे पूर्वजना विचक्रिरे यस्यां देवा असुरानभ्यवर्तयन् गवाम् पूर्वे पूर्वजना विचक्रिरे यस्यां देवा असुरानभ्यवर्तयन् गवामश्वानावयाजश्चविष्ठा भगं वर्जः पृथिवी नो दधात् विश्वंभरा वसुधानी प्रतिष्ठा हिरण्यवक्षा जगादो निवेशानी वैश्वानरं बिभ्राती भूमिरग्निमिन्द्रार्षभा द्रवेणेनो दधात् यां रक्षन्त्य स्वप्ना विश्वदानीं देवा भूमिं पृथिवीमप्रमादं सा नो मधुप्रियं दोहामथो वक्षत वरचसा यार्णवेधि सरिलमग्रासीद्यां मायाभिरन्वचारन्मनीषिणः यस्या हृदायं परमे व्योमं सत्येनावृतममृतं पृथिव्याः सा नो भूमिस्तुषिं बलं राष्ट्रे दधातूत्तमे यस्यामावः परिचराः समानीराहोरात्रे अप्रमादं चरन्ति सा नो भूमिर्भूरि धारापयो दुहामथो क्षतुवरचसा यामश्विनावमी माता विष्णुर्यस्यां विचक्रमे इन्द्रो याञ्चक्र आत्मनेन मित्रां शचीपतिः सा नो भूमिर्विसृजतां माता पुत्राय मे पयाः गिरयस्ते पर्वता हिमवन्तोरण्यन्ते पृथिवीस्यो नमस्तु बभ्रं कृष्णां रोहिणीं विश्वरूपां ध्रुवां भूमिं पृथिवीमिन्द्रागुप्तां अजीतो हातो अक्षतोऽध्यष्ठां पृथिवीमहं यत्ते मध्यं पृथिवी यच्च नभ्यं यास्त ऊर्जस्तन्वः सम्बभूवुः तासो नो धेयविनः भूमिः पुत्रो अहं पृथिव्याः पर्जन्यः पिता सो नः पिपरतु यस्यां वेदिं परिगृह्णन्ति भूम्यां यस्या यज्ञं तन्वते विश्वकर्माणः यस्यां मीयन्ते स्वरवः पृथिव्यामूर्ध्वा शुक्रा आहुत्या पुरस्तात् सा नो भूमिर्वर्धयद्वर्धमाना यो नो द्वेषत्पृथिव्यः प्रेतन्याद्योभिदासान्मनसा यो वधेना तन्नो भूमिरन्धय पूर्वकृत्वरि त्वज्जातास्त्वयि चरन्ति मर्त्यास्त्वं विवर्षिद्धिपदस्त्वं चतुष्पदः तवे मे पृथिवी पञ्चमानवा एभ्यो ज्योतिरमृतं मर्त्येभ्य उद्यं सूर्यो रश्मिभिरातनोति तानः प्रजाः सन्तु हृतां समग्रावाचो मधु पृथिवी देहि मह्यम् विश्वस्वं मातरमोषाधीनां ध्रुवां भूमिं पृथिवीं धर्माणाधृतां शिवां स्यो नामनुचरेम विश्वः महत्सदस्थं महतीव भूविध महान् वेग यजुर्वे वधुष्टे मां स्वेन्द्रो रक्षत्यप्रमादं सा नो भूमे प्ररोचय हिरण्यस्येव सन्दृशिमानो द्विक्षत कश्चन अग्निर्भूम्यामोषाधीष्वग्निमापो बिभ्रत्यग्निरश्मासु अग्निरन्तः पुरुषेषु गोष्वेष्वग्नयः अग्निर्दिवातापत्यग्नेर्देवस्योर्वान्तरिक्षम् अग्निं मर्ता स इन्धते हव्यवाहं कृतप्रियम्
अग्निवासा पृथिव्याजितज्ञोऽस्तुषीमन्तं संशीतं माकृणोतु भूम्यां देवेभ्यो ददति यज्ञं हव्यमरं कृतम् भूम्यां मनुष्या जीवन्ति स्वधयान्नेन मर्त्याः सा नो भूमिः प्राणमायुर्दधातु जरदृष्टिं मा पृथिवी कृणोतु यस्ते गन्धः पृथिवी सम्भभुवयं बिभ्रत्योषाधयोयमापाः यं गन्धर्वा अप्सरषष्टभेजिरेते नामासुरभिं कृणुमानो दक्षत कश्चन यस्ते गन्धः पुष्कारमाविवेशयं संजभ्रः सूर्यायाविवाहे अमर्त्याः पृथिवी गन्धमग्रेते नामा सुरभिं कृणुमानो दक्षत कश्चन यस्ते गन्धः पुरुषेषु स्त्रीषु पुंसु भगो रुचिः यो अश्वेषु वीरेषु यो मृगेषु दहस्तिषु कन्यायां वर्चो यद्भूमे तेनास्माम् अभि संसृजमानो दक्षत कश्चन शिला भूमिरश्मापांसु सा भूमिः सन्धृता धृता तस्यै हिरण्यवक्षसे पृथिव्या आकरण्णमः यस्यां वृक्षा वानस्पत्या ध्रुवास्तिष्ठन्ति विश्वः पृथिवीं विश्वधाय सन्धृतामच्छा वदामसि उदीराण उदासीनास्तिष्ठन्तः प्रक्रामन्दः पद्भ्यां दक्षिणसव्याभ्यां माव्याधिष्महि भूम्याम् विमृग्वारीं पृथिवीमावदामि क्षमां भूमिं ब्रह्माणावावृधानाम् ऊर्जं पुष्टं बिभ्रातीमन्नभागं घृतं त्वाभिनिषीदेम भूमे शुद्धा न आपस्तन्वेक्षरन्तु यो नः सेतुरप्रिये तन्निदध्मः पवित्रेण पृथिवीमात्पूनामि यास्ते प्राचीः प्रदिशो या उदीचीर्यास्ते भूमे अधराद्याश्च पश्चात् स्यो नास्तामह्यञ्जराते भवन्तु मानि वप्तं भुवने शिष्यायाणः मानः पश्चान्मा पुरस्तानुदिष्ठामोत्तरादधरादुत स्वस्ति भूमेन भवमावेदन परिपन्थिनो वरीयो यावयावधम् यावत्ते विपश्यामि भूमे सूर्येण मे दिना तावन्मे चक्षुर्मामेष्टोत्तरामुत्तरां समाम् यच्छयानः पर्यावर्ते दक्षिणं सव्यमभिभूमे पार्श्वम् उत्थानास्त्वा प्रतीचीं यत्पृष्टिभिरधिषेमाहे माहिंसीस्तत्र नो भूमे सर्वस्य प्रदिशीवरि यत्ते भूमे विखनामि क्षिप्रं तदपि रोहतु माते मर्मा विवृग्वरि माते हृदयमर्पिबम् ग्रीष्मस्ते भूमे वर्षाणि शरध्ये मन्दः शिशिरो वसन्तः ऋतवस्ते विहिताः यनीराहोरात्रे पृथिवीनो दुहाताम् यापा सर्पं विजमाना विमृग्वरी यस्यामासन्नग्नयो ये अप्सुवान्तः परादस्योऽन्ददातीदेवपि योनिन्द्रं वृढाना पृथिवीन वृत्रम् शक्राय दध्रे वृषभाय वृष्णे यस्यां सदोहविर्धाने यूपो यस्यान्निमीयते ब्रह्माणो यस्यामर्चन्द्रग्भिः साम्ना यजुर्विदाः युज्यन्ते यस्यामृत्विजः सोममिन्द्राय पातावे यस्यां पूर्वे भूतकदर्शा योगा उदा नृचुः सप्तसत्रेण वेधसो यज्ञेन तपसा सह सा नो भूमिरादिषतु यद्धनं कामयामहे भगो न प्रयुङ्क्तामिन्द्रायेतु पुरोगमः यस्यां गायन्ति नृत्यन्ति भूम्यां मर्त्याव्ययीलवाः युध्यन्ते यस्यामाक्रन्दो यस्यां वदाति दन्धुभिः सा नो भूमिः प्रणोददां सपत्नान् सपत्नं मा पृथिवी क्रीणोतु यस्यामन्नं व्रीह्यभौ यस्या इमाः पञ्चाकृष्टयः भूम्यै पर्जन्या पत्नी नमोऽस्तु वर्षमेतसे यस्याः पुरो देवक्रेताः क्षेत्रे यस्या विकुर्वते प्रजापतिः पृथिवीं विश्वगर्भामाशामाशामरण्यान्यः कृणोतु
निधिं बिभ्राति बहुधा गुहा वसो मणिं हिरण्यं पृथिवी दधातु मे वसो निनो वसुधारा समाना देवी दधातु मनस्य माना जनं बिभ्राति बहुधा विवाच सन्नाना धर्माणं पृथिवी याधौकसं सहस्रंधारा द्रवीणस्य मेधुहां ध्रुवेव धेनुर्णाव स्फुरन्ति यस्ते सर्पो वृश्चिकस्तृष्टदं श्माहे मन्दजब्धो भ्रमलो गुहाशये कृमिर्जिन्वत् पृथिवी यद्यतेजादिप्रावृषी तन्नः सर्पन्मोपाशिवं तेना नो मृडा एते पन्था नो बहवो जनाय नारदस्य वर्त्मानः षष्टयादवे यैः सञ्चरन्त्युभये भद्रपापास्तं पन्थानं जये मयेमानमित्रमातस्करं यच्छिवन्ते नानो मृडा मल्वं बिभ्राति गुरुभृद्भद्रपापस्य निधनन्ति दिक्षुः वराहेण पृथिवीशं विदानाशूकराय विजिहीते मृगाय एतारण्याः पशवो मृगावने हिताः सिंहा व्याघ्राः पुरुषादश्चरन्ति कुलं वृकं पृथिवी दुच्छुनामितरक्षीकां रक्षोपावाधयास्मद एकन्धर्वा अप्सरसो ये चारायाः किमीदिनाः पिशाचान् सर्वा रक्षितानस्मद्भूमे यावया यान् द्विपादः पक्षिणः सम्पदन्ति हंसाः सुपर्णाः शकुनावयांसि यस्यां वातो मातरिष्वेया ते रजांसि कृण्वंश्चावयंश्च वृक्षान् वातस्य प्रवामोपवामनो वात्यर्चिः यस्यां कृष्णमारुणञ्च संहीते अहोरात्रे विहीते भूम्यामधि वर्षेण भूमिः पृथिवी वृता वृता सानो दधातु भद्रया प्रिये धामानि धामनि द्यौश्चाम इदं पृथिवी चान्तरिक्षं च मे व्यजाः अग्निः सूर्य आपो मेधां विश्वे देवाश्च सन्दादुः अहमस्मि समान उत्तरो नाम भूम्याम् अभीषाडस्मि विश्वाषाढाशामाशां विषासहिः अदो यद्देव्य प्रधामाना पुरस्ताद्देवैरुक्ताव्यसर्पो महित्वम् आत्वा सुभूतमाविषत्तदानीम कल्पयथाः प्रदेशश्च तस्रः ये ग्रामा यदरण्यया सभा अधिभूम्याम् ये सङ्ग्रामा समेतयस्तेषु चारुवदे मते अश्वा इव रजो दुद्वेविताञ्जनान्य आख्येयन् पृथिवीं यदजायत मन्द्राग्रे त्वारी भुवनस्य गोपा वनस्पतीनां गृभिरौषाधीनां यद्वदामि मधुमत्तद्वदामि यदीक्षे तद्वानन्दिमा द्विषीमानस्मि ज्योतिमानवान्यान् हन्मिदोधातः क्षन्ति वासुरविश्यो नाकीलालोधनीपयस्वती भूमिरधिब्रवीत् मे पृथिवीपयसा सह यामन्वै छद्धविषा विश्वकर्मान्तरर्णवेरदासि प्रविष्टाम् भूयिषियां पात्रन्निहितं गुहायदाभिर्भोगे अभवन्मातृमध्याः त्वमस्यावपानी जनानामदीदिः कामदुःखापप्रधाना यत्ता ऊरं दत्ता पूरयादिप्रजापादिः प्रथमजारितस्य उपस्थास्ते अनमीवा अयक्ष्मा अस्मभ्यं सन्तु पृथिविप्रसूताः दीर्घन्न आयः प्रतिबुध्यमाना वयन्तुभ्यं बलिहृदस्याम भूमे मातर्निधे हिमा भद्रया सुप्रतिष्ठितम् संविधानादिवाकवे श्रियां माधेहि भूत्या नडमारोहनते अत्र लोक इदं शीशं भागधेयन्त एहि योगोषु यक्ष्मः पुरुषेषु यक्ष्मस्तेन त्वं साकमाधरां परेहि आकाशं सदृशं साभ्याङ्करेण अनुकरेण च यक्ष्मं च सर्वं तेनेतो मृत्युं च निराजामसि निरितो मृत्युर्निरेतिर्निरातिमजामसि यो नो द्वेष्टितमध्यग्ने अक्रव्याद्यमुद्युष्मस्तमुदे प्रसुवामसि यद्यग्निः क्रव्याद्यदेवा व्याघ्र इमं गोष्ठं प्रविवेशान्योकाः तं माषाज्यं कृत्वा प्रहीणोमि दूरं स गच्छत्यप्सुषदोऽप्यग्नीन यत्त्वा क्रुद्धाः प्रचक्रुर्मन्युना पुरुषे मृते
सुकल्पामग्ने तत्त्वया पुनस्तो दीपयामसि पुनस्त्वादित्या रुद्रावसावः पुनर्ब्रह्मा वसो नीतिरग्ने पुनस्त्वा ब्रह्मणस्पतिरादा दीर्घायित्वाय शतशारदाय यो अग्निः क्रव्यात् प्राविवेशान् गृहमिमं पश्यन्नितारं जातवेदसम् तं हरामि पितृयज्ञाय दूरं सघर्ममिन्धां परमे सधस्ते क्रव्यादामग्निं प्रहीणोमि दूरं यमराज्ञो गच्छदुरिप्रवाहः इहायमितारो जातवेदादिभ्यो हव्यं वाहतु प्रजानन् क्रव्यादामग्निमीषितो हरामि जनान् दृम्हन्तं वज्रेण मृत्युम् निदंशास्मिकार्हापत्येन विद्वान् पितॄणां लोकेऽपि भागो अस्तु क्रव्यादामग्निं शाशमानमुक्थियां प्रहीणोमि पथिभिः पितृयाणैः मा देवयानैः पुनरागात्रैवैधि पितृषो जागृहित्वम् समिन्दते शङ्कासुरं स्वस्तये शुद्धा भवन्तः श्रुतायः पावकाः जहातिरिप्रमत्येन येति समिद्धो अग्निः सुपुना पुनाति देवो अग्निः शङ्कासुरो दिवस्पृष्ठान्यारोहत मुच्यमानो निरेण सोमो गस्माम् अशस्त्याः अस्मिन् वयं शङ्कासुके अग्नौ रिप्राणे मृद्महे अभूम यज्ञा शुद्धा प्रण आयुंषिता ऋषत शङ्कासुको विकासुको निरृथो यष्टानिस्वरः ते ते यक्ष्मं सवेदसो दूराद्दूरमानीनषन् यो नो अश्वेषु वीरेषु यो नो गोष्वजाविषु क्रव्यादन्निर्णो दामसि यो अग्निर्जानयोपानः अन्येभ्यस्त्वा पुरुषेभ्यो गोभ्यो अश्वेभ्यस्त्वा निःक्रव्यादन्नु दामसि यो अग्निर्जीवितयोपानः यस्मिन् देवामृजत यस्मिन् मनुष्या उद तस्मिन् घृतस्तावो दृष्ट्वा त्वमग्ने दिवं मृह समिद्धो अग्न आहुत सनोमाभ्यपक्रमीः अत्रैव दीदिहिद्यभिजोक्त सूर्यं दृशे शीसे मृढ्वन्नडे मृढ्वमग्नौ शङ्कासुके च यद अथो अव्यां रामायां शीर्षक्तिमुपबर्हाणे शीशे मलं साधयित्वा शीर्षक्तिमुपबर्हाणे अव्यामसिक्न्यां दृष्ट्वा शुद्धा भावत यज्ञियाः परं मृत्यो अनुपरे हि पन्थायस्ता एष इतारो देवयानाद चक्षुष्मते शृण्वते ते ब्रवीमीहे मे वीरा बहवो भवन्तु इमे जीवा विवृतैरावावृत्रन्नभूद्भद्रा देवहूतिर्णो अद्य प्राञ्चो अगामनृतये हसाय सुवीरासो विदथमावदेम इमं जीवेभ्यः परिधिन्दधामि मैषान्नुगादपारो अर्थमेतम् शतं जीवं दशरथः पुरुचि स्थिरो मृत्युं दधदां पर्वतेन आरोहतायुर्जरसं वृणाना अनुपूर्वं यतमानायतिस्थ तान् वस्त्रष्टा सुजनीमा सुजोषाः सर्वमायुर्णयत जीवानाय यथाहान्यन् पूर्वं भवन्ति यथर्तवृतभिर्यन्ति साकम् यथा न पूर्वमपारो जहात्ते वाधातरायूंषि कल्पयैषाम् अश्मन्वतीरीयते सम्रावध्वं वीरयध्वं प्रतरता सखायः अत्राजहितये असन्दुरे वा अनमीवानुत्तारे माभिवाजान् उत्तिष्ठता प्रतरता सखायोऽश्मन्वती नदीस्यन्दत इयम् अत्राजहितये असन्न शिवा शिवांस्यो नानुत्तारे माभिवाजान् वैश्वदेवीं वर्चसाराभद्धं शुद्धा भवन्तः शुचायः पावकाः अतिक्रामन्तो दुरितापदानि शतं हिमा सर्ववीरमयेम उदीचीनैः पदभिर्वायुमद्भिरतिक्रामन्तो वारान् परेभिः त्रिसप्तकृद्वर्षायः परेता मृत्युं प्रत्यौहन् पदयोपानेन मृत्योः पदं योपयन्त एतद्राघीयायः प्रतरं दधानाः आसीना मृत्युर्नो दता सधस्थेथ जीवासो विदधमावदेम इमा नारीरविधवा सुपत्नीराञ्जानेन सर्वेषा संस्पृशन्ताम्
अनश्रवो अननीवा सुरत्ना आरोहन्तु जनायो योनिमग्रे व्याकरोमि हविषाहमेतौ तौ ब्रह्मणा व्याहङ्कल्पयामि स्वधा पितृभ्यो अजरां कृणोमि दीर्घेणायुषा समिमां सृजामि योनो अग्निः पितरो रत्स्वा अन्तरा विवेशामृतो मृत्येषु मह्यहन्तं परिगृह्णामि देवं मासो अस्मान् द्विक्षतमावयन्तम् अपावृत्यगारापत्यात् क्रव्यादा प्रेता दक्षिणा प्रियं पितृभ्य आत्मने ब्रह्मभ्य कृणुदा प्रियं द्विभागधनमादाय प्रक्षीणात्यवर्त्या अग्निः पुत्रस्य ज्येष्ठस्य यः क्रव्यादनिराहितः यत्कृषते यद्वानुते यच्चावस्नेना विन्दते सर्वं मर्त्यस्य तन्नास्ति क्रव्याच्चेदनिराहितः आयज्ञियो हतवर्चा भवति नैनेन हविरत्तावे छिनत्ति कृष्या गोर्धनाद्यं क्रव्यादानुवर्ताते मुहुर्गृद्यैः प्रवादत्यार्तिं मर्त्यो नीत्या क्रव्याद्यानग्निरन्तिगादान विद्वान्वितावति ग्राह्या गृह्याः संसृज्यन्ते स्त्रिया यन्म्रियते पतिः ब्रह्मैव विद्वानेषु यो यः क्रव्यादन्निरादधात् यद्रिप्रंशमालं चकृमयच्च दुष्कृतम् आपो मा तस्माच्छुम्भन्त्वग्ने सङ्कासुकाच्चयत् धराधीजीरावावृत्रन् प्रजानदेः पतेभिर्देवयानैः पर्वतस्य वृषभस्यादि पृष्ठे न वाशरन्ति सरितः पुराणीः अग्ने अक्रव्यान्निःक्रव्यादन्नुदादेव यजानं वः इमं क्रव्यादाविवेशायं क्रव्यादमन्वजात् व्याघ्रौ कृत्वा नानानन्दं हरामि शिवा परम् अन्तर्धिर्देवानां परिधिर्मानुष्याणामग्निर्गार्हापत्या उभयानन्तराश्रितः जीवानामाय प्रतिरत्वमग्ने पितॄणां लोकमपि गच्छन्तु ये मृताः सुरारपत्योपितपन्नरादिमुषा मूषां श्रेयासीं धेयस्मै सर्वानग्ने सह मानस्स पद्मूर्जं रयेमस्मासु धेहि सर्वानग्ने सह मानस्स पद्मानैषामूर्जं रयेमस्मासु धेहि इममिन्द्रं वह्निं वप्रेमन्वारावध्वं सवो निर्वक्षद्वरितादावद्याद तेनापाहत शरोमापतन्तेन रुद्रस्य परिपातास्ताम् अनड्वाहं प्लवमन्वारावध्वं सवो निर्वक्षद्वरितादावद्याद आरोहत सवितुर्नवमेतां षड्भिरुर्विभिरमदिन्दरेम आहोरात्रे अन्वेषिभिभ्रक्षेम्यस्तिष्ठन् प्रतराणः सुवीराः अनातुरान् सुमनासस्तल्पविभ्रोगे वनः पुरुषगन्धिरेधि आहोरात्रे अन्वेषिभिभ्रक्षेम्यस्तिष्ठन् प्रतराणः सुवीराः अनातुरान् सुमनासस्तल्पविभ्रज्योगे वनः पुरुषगन्धिरेधि ते देवेभ्यावृष्टन्ते पापं जीवन्ति सर्वदा क्रव्याद्यानग्रन्ति गादश्वा इवानुवपाते नडम् ये श्रद्धादानकाम्या क्रव्यादा समासते ते वा अन्येषां कुम्भीं पर्यादधति सर्वदा प्रेवाभिपतिषति मनसा मुहुरा वर्तते पुनः क्रव्याद्यानग्निरन्ति गादान विद्वान्वितावति अविः कृष्णाभागधेयं वशूनां शीसं क्रव्यादपि चन्द्रन्त आहुः माषाः पिष्ठाभागधेयन्ते हव्यमारण्यान्यागह्वारं सदस्व
ऋषिकाञ्जरदेविष्वातिल्पिञ्जं दण्डानं नडं तमिन्द्रायिद्वं कृत्वा यमस्याग्निर्निदाधौ प्रत्यञ्चामर्कं प्रत्यर्पयित्वा प्राविद्वान् पन्थां विह्याविवेश परामीषामसून्दिदेशा दीर्घेणायुषा समिमान् श्रेजामि पुमान् पुंसो देतिष्ठचर्मे हि तत्र वयस्व यतमाप्रियाते यावन्तावग्रे प्रथमं स मे यदस्तद्वां वयो यमराज्ये समानम् यावद्वां चक्षुस्तति वीर्याणि तावत्तेजस्तथा वाजिनानि अग्निशरीरं सचते यदयदोधा पक्वान्मेतुना सम्भवाथः समस्मिन् लोके समो देवयाने संस्मा समेतै यमराज्येषु ऊतौ पवित्रैरुपदध्वायेथा यद्यद्रेतोऽधिवां सम्बभूव आपस्पुत्रासो अभिसंवेषध्वमिवं जीवं जीवधन्याः समेत्या आपस्पुत्रासो अभिसंवेषध्वमिवं जीवं जीवधन्याः समेत्या तासां भजध्वममृतं यमाहुर्यमोदनं पचादेवाञ्जनित्री यं वां पिता पचादयं च मातारिप्राण्यर्मुक्त्यै शमलाच्च वाचः स ओदनशतधार स्वर्ग उभे व्यापनभासी महित्वा उभे नभासी उभयां श्लोकान्ययज्वानामभिजिता स्वर्गाः तेषाञ्ज्योतिषमान् मधुमान्यो अग्ने तस्मिन् पुत्रैर्जरसि संश्रायेथाम् प्राचीं प्राचीं प्रदिशमारभेथामेकं लोकं षड्दधानाः सजन्ते यद्वां पक्वं परेऽभीष्टमग्नो तस्य गुप्ता ये दम्पती संश्रायेथाम् दक्षिणां दिशामभिनक्षमाणौ पर्यावर्तेथामभिपात्रमेतद् तस्मिन्वायमः पितृभिः संविधानः पक्वाय शर्मा बहुलण्यच्छात् प्रतीची दिशामियमिद्वरं यस्यां सोमो अधिपा मृढिता च तस्यां श्रयेथां सुकृतस्सेथामधा पक्वान् मिथुना सम्भवाथः उत्तरं राष्ट्रं प्रजयोत्तरावद्दिशामुदीची कृणवन्नो अग्रं पाङ्कं छन्दः पुरुषो बभूव विश्वैर्विश्वाङ्गैः सह सम्भावेम ध्रुवेयं विराण्णमोऽस्त्वस्यै शिवा पुत्रेभ्य उततमह्यामस्तु सानो देव्यदिते विश्ववारैर्यायिपगोपाभिरक्षपक्वम् पिते वा पुत्रानभिसं स्वाजस्वन शिवानो वाता इव वान्तु भूमौ यमोदनं पचातो देवते इह तन्नस्तप उत सत्यं चावेत्तु यद्यत् कृष्णशाकुन एह गत्वा सरन् विषक्तं बिल आससादा यद्वादास्यार्द्रहस्ता समन्त उरुकालं मुसालं शुम्भतापः अयं ग्रावा पृथुबुध्नो वयोधा हूतः पवित्रैरपाहन्तुरक्षाः आरोह चर्म महिषर्मा यच्च मादम्पती पौत्रमघम् अयं ग्रावा पृथुबुध्नो वयोधा हूतः पवित्रैरपाहन्तुरक्षाः आरोह चर्म महिषर्मा यच्च मादम्पती पौत्रमघन्निगाताम् वनस्पतिः सह देवैर्न आगन् रक्षः पिशाचाम् अपबाधमानः स उच्छ्रायादै प्रवादादिवाजन्ते न लोकाम् अभिसर्वाञ्जयेम सप्तमेधान् पशवः पर्यगृह्णन् ययेषाञ्ज्योतिष्माम् उदयश्चकर्ष त्रयस्त्रिंशद्देवतास्तान् साजन्ते धनस्वर्गमभिनेष लोकम् स्वर्गं लोकमभिनो न यासि सञ्जायया सह पुत्रैः स्याम गृह्णामि हस्तमनुमयि त्वत्र मानस्तारीन्निर्रेतिर्मो अरातिः ग्राहिं पाप्मानमदिताम् आयामतमो व्यस्य प्रवदासि वल्गु वानस्पत्य उद्यातो माजेहिं शीर्मातण्डुलं विशारीर्देवयन्तम् विश्वव्याजाकृतपृष्ठो भविष्यन् स यो निर्लोकमुपायाह्येतम् वर्षवृद्धमुपायच्च शूर्वन्दुषं पललावानपततवेनक्तु
त्रयो लोका सम्मिदा ब्राह्मणेन देवरेवासौ पृथिव्यान्तरिक्षम् अंशोन् गृहीत्वान्वारभेथामाप्यायन्ताम् पुनरायन्तु शूर्पमम् पृथग् रूपाणि बहुधा पशूनामेकरूपो भवसि संसमृद्ध्या एतान् त्वचं लोहिनीन्तान्नोदस्वग्रावाशुम्भाति मलग इव वस्त्रा पृथिवीं त्वा पृथिव्यामावेशयामि तनोः समानी विवृता त एषा यद्यद्युक्तं लिखितमर्पाणेन तेन माशुश्रोर्ब्रह्मणापि तद्वापामि जनित्रीव प्रतिहर्यासि सूनं सन्त्वा दधामि पृथिवीं पृथिव्याम् उखा कुम्भी वेद्या मां व्यधिष्ठा यज्ञायुधैराज्येनातिशक्ता अग्निः पचन् रक्षतत्वा पुरस्तादिन्द्रो रक्षतु दक्षिणतो मरुत्वान् वरुणस्त्वा ब्रह्माद्धरुणे प्रतीच्या उत्तरा त्वा सोमः सन्दधातै भूताः पवित्रैः पवन्ते अभ्राद्यं जयन्ति पृथिवीं च लोकान् ताजीवराजीवधन्याः प्रतिष्ठाः पात्र आसिक्ताः पर्यग्निरिन्दाम् आयन्ति दिवः पृथिवीं सजन्ते भूम्याः सजन्ते अद्यन्तरिक्षम् शुद्धा सतीस्ता उशुम्भन्त एव तानः स्वर्गमविलोकन्नायन्तु उदेव प्रभ्वीरुत संमीता स उत शुक्राश्रुतयश्चामृता सह तावोदनन्दम् पादिभ्याम् प्रविष्टा आपश्यन्ति पचता सुनाथाः सङ्ख्यादास्तोका पृथिवीं सजन्ते प्राणापानैः संमीता कोषाधीभिः असङ्ख्याता ओप्यमाना सुवर्णा सर्वम् व्यापुषुतायश्रुचित्वम् उद्योधन्त्यभिवल्गन्ति दप्ताः फेनामस्यन्ति बहुलांश्च बिन्दून् योषेव दृष्ट्वा पतिमृत्वीयायैस्तैस्तण्डुलैर्भवता समापः उत्थापयसीरतो बुध्न एनाद्भिरात्मानामविसंस्पृशन्ताम् अमासि पात्रैरुदकं यदेतन्मिताः प्रदेशो यदीमाः प्रयच्छ परशुं त्वरयाः रौषमहिं सन्त ओषधीर्दान्तपर्वन् यासां सोमः परिराज्यं बभुवामन्युतान् विरुधो भवन्तु नवम्बर्हिरोदनाय श्रीद प्रियं हृदश्चक्षुषो वल्गवस्तु तस्मिन् देवाः सह दैवीर्वेषन्तिमम् प्राष्टन्वृतभृषद्य वनस्पतेस्तीर्णमासीदपरिरग्निष्टो मयि सम्मित देवाभिः त्वष्ट्रेव रूपम् सुकृतम् स्वदित्यैना एहाः परिपात्रे ददृशाम् षष्ट्याम् शरत्सो निधिप अभीच्छाक्वेनाभ्यष्णवादै उपयीनाम् जीवान् पितरश्च पुत्रा एतम् स्वर्गम् गमयान्तामग्नेः धर्ता ध्रियस्वधरुणे पृथिव्या अच्युतम् त्वा देवदाश्चावयन्तु तन्त्वादम्पती जीवन्तौ जीवपुत्रा उद्वासयातः पर्यग्निधानादौ सर्वान् समागा अभिजित्य लोकान् यावन्तः कामाः समतीत्रिपस्तान् विगाहेथामायवानम् च दर्विरेकस्मिन् पात्रे अध्युद्धारयिणम् उपस्त्रिणीः प्रभय पुरस्ताद्घृतेन पात्रमभिघारयैतद वाश्रेवो श्रातरूणम् स्तनस्य विमन्दे वासोऽभिहिङ्क्रीणोत उपास्तरीरकारो लोकमेतमुरुः प्रथदामसाम स्वर्गः तस्मिञ्छ्रयादय महिषः सुपर्णो देवा एनम् देवताभ्यः प्रयच्छान् यद्यज्जाया पचादि त्वत्परः परः पतिर्वाजाये त्वत्तिरः
सन्तसृजेधां सभान्तरस्तु सम्पादयन्तौ सह लोकमेकम् यावन्तो अस्य दिवीं सदन्ते अस्मत्पुत्राः परिवेशं बभूवुः सर्वांस्ताम् उपपात्रे भयेधान्नाभिञ्जानानाशिशवस्समायान् वसोर्याधारा मधुना प्रवीणा घृतेना मिश्रा अमृतस्य नाभयः सर्वास्तावरुन्धे स्वर्गषष्ट्यां शरत्सु निधिपा अभीच्छाद विधिं निधिपा अभ्ये नमिच्छादनीश्वरा अभिदस्सन्तु ये न्ये अस्माभिर्दत्तो नीदस्वर्गस्त्रिभिः काण्डैः स्त्रीन् स्वर्गानारुक्षत अग्निरक्षस्तवतु यद्विदेवं क्रव्यात् पीशा च इहमप्रभास्ता नुदामा एनमपरुद्धमो अस्मदादित्या एनमङ्गीरसस्सजन्ताम् आदित्येभ्यो अङ्गीरोभ्यो मद्विदं घृतेन मिश्रं प्रतिवेदयामि शुद्धहस्तौ ब्राह्मणस्यानिहत्येतं स्वर्गासु कृतावीतम् इदं प्रापामुत्तमं काण्डामस्य यस्मान् लोकात् परमेष्ठी समाप आशिञ्ज सर्वैर्घृतवत्समं ध्येष भागो अङ्गीरसो नो अत्र सत्याय च तपसे देवताभ्यो निधिंषे वधिं परिदद्म एतम् मानो द्वितेव गान्मा समित्यां मास्मान्यस्मा उत्सृजत पुरामत अहं पचाम्यहं ददामि ममेद कर्मन् करुणेधि जाय कौमारो लोको अजनिष्ठ पुत्रोऽन्वारवेधाम् वया उत्तरावद न किल विषमत्र नाधारोऽस्मिन्नयन्मित्रैः सममान एति अनूनं पात्रं निहितन्न एतत्पक्तारं पक्वः पुनरावेशादि प्रियं प्रियाणां कृणवामतमस्ते यन्तु यतमे द्विषन्ति धेनुरानड्वान्वयो वय आयदेव पौरुषेमपवृत्युन्नोदन्तु समग्नयो विदिरण्यो अन्यय ओषाधीः स च देयश्च सिन्धून समग्नयो विदुरन्यो अन्यय ओषाधीः स च देयश्च सिन्धून यावन्तो देवा दिव्याः तपन्ति हिरण्यं ज्योतिः पचातो बभूव एषा त्वचां पुरुषे चम्बाभूवानग्नाः सर्वे पशवो ये अन्ये क्षत्रेणात्मानं परिधापयाथो मोदं वा सोमुखामोदनस्य यदक्षेषु वदा यत्समित्यां यद्वावधानृतं वित्तकाम्या समानन्दं तोमभिसंवसानौ तस्मिन् सर्वं शमालं सादयाथ वर्षं वर्ष्वापि गच्छ देवां स्वचो धूमं पर्युत्पादयासि विश्वव्याचाकृतपृष्ठो भविष्यन् सयो निर्लोकमुपायाह्येतम् तन्वं स्वर्गो बहुधा विचक्रे यथा विदात्मन्नन्यवर्णाम् अपाजयेत् कृष्णामृषादीं पुनः नो या रोहिणीतां ते अग्नौ जुहोमि प्राच्यैत्वादिशेऽग्नयेऽधिपतये सिताय रक्षित्र आदित्यायेषु मते एतं परिदद्मस्तन्नो गोपायतास्माकमैतोः एतं परिदद्मस्तन्नो गोपायतास्माकमैतोः दृष्टन्नो अत्र जरसे निनेषज्जरा मृत्यवे परिणो ददात्त्वथा पक्वेन सहजं भावेम दक्षिणायै त्वादिश इन्द्रायाधिपतये तिरश्चिराजे रक्षित्रे यमायेषु मते एतं परिदद्मस्तन्नो गोपायतास्माकमैतोः दृष्टन्नो अत्र जरसे निनेषज्जरा मृत्यवे परिणो ददात्त्वथा पक्वेन सहजं भावेम प्रतीच्यै त्वादिशे वरुणायाधिपतये प्रदाकवे क्षित्रेन्नायेषु मते एतं परिदद्मस्तन्नो गोपायतास्माकमैतोः
दिष्टन्नो अत्र जरसेनेषज्जरा मृत्यवे परिणो ददात् तथा पक्वेन सह सम्भवेम उदीच्यैत्वादशे सोमायाधिपतये सुजाय रक्षित्रेषण्यायिषु मत्यै एतं परिदद्मस्तन्नो गोपायतास्माकमयितोः दिष्टन्नो अत्र जरसेनिने षज्जरा मृत्यवे परिणो ददात् तथा पक्वेन सह सम्भवेम उदीच्यैत्वादिशे सोमायाधिपतये सुजाय रक्षित्रेषण्यायिषु मत्यै एतं परिदद्मस्तन्नो गोपायतास्माकमयितोः दिष्टन्नो अत्र जरसेनिने षज्जरा मृत्यवे परिणो ददात् तथा पक्वेन सह सम्भवेम ध्रुवायैत्वादिशे विष्णवेधिपतये कल्माषग्रीवाय रक्षित्रोषादीभ्य इषुमतीभ्यः एतं परिदद्मस्तन्नो गोपायतास्माकमयितोः दिष्टन्नो अत्र जरसेनिने षज्जरा मृत्यवे परिणो ददात् तथा पक्वेन सह सम्भवेम ऊर्ध्वायैत्वादिशे बृहस्पतयेधिपतये श्रुत्राय रक्षित्रे वर्षायेषु मते एतं परिदद्मस्तन्नो गोपायतास्माकमयितोः दिष्टन्नो अत्र जरसेनिने षज्जरा मृत्यवे परिणो ददात् तथा पक्वेन सह सम्भवेम ददामीत्येव ब्रूयातनो चैनामवत्सदा वशाम् ब्रह्मभ्यो याचदभ्यस्तत्प्रजावदवत्यवद प्रजया सविक्रीणीते पशुभिश्चोपादस्यति याशेयेभ्यो याचद्भ्यो देवानाङ्गानदित्सदि कूटयासि संशीर्यन्ते श्रोणया काणमर्दति मण्डया दह्यन्ते गृह्याः काणया दीयते स्वम् वीलोहितो अधिष्ठानाच्छक्नो विन्दति गोपादिम् तथा वटाया संविद्यन् दुरदभ्नायुच्यसे पदोरस्य अधिष्ठानात् विक्लिन्दुर्नाम विन्दति अनामनात् संशीर्यन्ते या मुखेनोपजिघ्राति यो अस्याः कर्णावास्कुनोत्यास देवेषु वृष्टते लक्ष्मा कुर्व इति मन्याते कनीयः कृणुते स्वम् यदस्याः कस्मैचिद्भोगाय बालान् कश्चित् प्रकृन्दति ततः किशोरा म्रियन्ते वत्सांश्च घातु कोवृकाः यदस्या गोपादो सत्यालो मध्वांक्षो अजीहिडद ततः कुमारा म्रियन्ते यक्ष्मो विन्दत्यनामनाद यदस्याः फल्गूलनं षकृद्दासी समस्यादि ततोपारूपं जायते तस्मादव्येषदेनाशः जायमानाभिजायते देवान् सब्राह्मणान् वशा तस्मात् ब्रह्मभ्यो देयैषा ददाहुः स्वस्य गोपानम् येनावनिमायन्ति तेषाम् देवकृता वशा ब्रह्मज्ञेयम् ददब्रुवन्येषान्निप्रियायते य आर्षेयेभ्यो याचद्भ्यो देवानाङ्गानदित्सति आस देवेषु वृष्टते ब्राह्मणानाम् च मन्यवे यो अस्य स्याद्वशा भोगो अन्यामिच्छेद तर्हि सः हिंस्ते अदत्ता पुरुषं याचिदाञ्जनदित्सति यथा देवधिर्निहितो ब्राह्मणानां तथा वशा तामेतदच्छायन्ति यस्मिन् कस्मिंश्च जायते स्वमेतदच्छायन्ति यद्वशां ब्राह्मणा अभि यथैनानन्यस्मिन् जिनीया देवास्या निरोधानम् चरे देवात्रयीहायणादविज्ञातगदा सति वशाञ्च विद्यान्नारदब्राह्मणास्तर्हेष्याः ये नाम वशामः देवानान्निहितन्निधिम् उभौ तस्मै भवा सर्वोपरिक्रमेषु मत्स्यतः यो अस्या ऊधो न वेदाथो अस्यास्तनानुदा उभयेनैवास्मैन्दुहे दातुञ्चेदशकद्वशाम् यो अस्या ऊधो न वेदाथो अस्यास्तनानुदा उभयेनैवास्मै दुहे दातुञ्चेदशाकद्वशाम् दुरदभ्नैनमाशाय याचिताञ्जनदित्सति नास्मै कामा समृद्ध्यते यामदत्त्वा चिकीर्षति देवावशामाया जन्मुखम् कृत्वा ब्राह्मणम् तेषाम् सर्वेषामदधेडन्येति मानुषः हेळम् पशूनान्येति ब्राह्मणेभ्यो दधद्वशाम् देवानान्निहितम् भागम् मर्त्यश्चेन्निप्रियायते
यदन्ये शतं याचेयुर्ब्राह्मणा गोपादिं वशाम् अथ एनां देवा अब्रुवन्नेवं हविदुषो वशाम् य एवं विदुषे दत्त्वा धानेभ्यो ददद्वशाम् दुर्गा तस्मा अधिष्ठाने पृथिवी सह देवता देवावशामया जन्यस्मिन्नग्रे अजायत तामेतां विद्यान्नारदः सह देवैरुदाजत आनपत्यमपशुं वशा क्रीणोति पुरुषम् ब्राह्मणैश्च याचितामथैनान्यप्रियायते अग्निहोमाभ्यां कामाय मित्राय वरुणाय च तेभ्यो याचन्ति ब्राह्मणास्तेष्वावृष्टते ददद यावादस्य गोपातिर्नोपाशृणु यादृज स्वयं चरेदस्य यावादस्य गोपातिर्नोपाशृणु यादृज स्वयं चरेदस्य तावत् घोषणास्य श्रुत्वा गृहे वसेत यावादस्य गोपातिर्नोपाशृणु यादृज स्वयं चरेदस्य तावत् घोषणास्य श्रुत्वा गृहे वसेद यो अस्यार्य च उपश्रुत्वाथ गोष्वचीचरद आयुष्ट तस्य भूतिञ्च देवावृष्टन्ति हीडिताः वशाचरन्ति बहुधा देवानान्निहितो निधिः आविष्कृणुष्वरूपाणि यदास्थामजिघांसति आविरात्मानं कृणुते यदास्थामजिघांसति अधो ब्रह्मभ्यो वशायाञ्च्याय कृणुते मनः मनसा सङ्कल्पयति तद्देवाम् अपि गच्छति ततो ब्रह्माणो वशामुपप्रयन्ति याचितुम् स्वधाकारेण पितृभ्यो यज्ञेन देवताभ्यः दानेन राजन्यो वशाय मातर्हेणन्न गच्छति वशा माता राजन्यस्य तथा सम्भूतमग्रशः तस्याहुरनर्पणं यद्ब्रह्मभ्यः प्रदीयते यथा ज्यं प्रगृहीतमालुम्बेत् सृजो अग्नये एवाह ब्रह्मभ्यो वशामग्नय आवृष्टते ददद पुरोडाशावत्सासु दुःखा लोके स्मा उपदिष्टति सास्मै सर्वान् कामान् वशा प्रददुषे दुहे सर्वान् कामान् यमराज्ये वशा प्रददुषे दुहे अथाहुर्नारकं लोकं निरुन्धानस्य याचिताम् प्रवीयमानाचरति क्रुद्धा गोपादये वशा वेहतं मामन्यमानो मृत्योः पाशेषु बध्यताम् यो वेहतं मन्यमानो मा जपचादे वशाम् अभ्यस्य पुत्रान् पौत्रांश याचयाते बृहस्पतिः महादेशावातपति चरन्ति गोषु गौरपि अथोह गोपादये वशा ददुषे विषन्दुहे प्रियं पाशूनां भवति यद्ब्रह्मभ्यः प्रदीयते अथो वशायास्तद्व्ययं यद्देवत्राह विष्यात् या वशा उदकल्पयन् देवा यज्ञादुदेत्या तासां विलिप्त्यं भीमामुदा कुरुत नारदः तान् देवा अमीमां सन्तवशेयामवशेति तामब्रवीन्नारद एषा वशानां वशतमेति कतिनु वशानारदयास्त्वं वेत्थ मनुष्यजाः तास्वा पृच्छामि विद्वांसं कस्यानाश्नीयादब्राह्मणः विलिप्त्या बृहस्पते याच सूतवशावशा तस्यानाश्नीयादब्राह्मणो याशंसेत भूत्याम् नमस्ते अस्तु नारदानुष्ठु विदुषे वशा कथमासां भीमत मायामदत्त्वा पराभवेद विलिप्तीया बृहस्पतेऽथो सूतवशावशा तस्यानाश्नीयाद ब्राह्मणो य आशंसेत भूत्याम् त्रीणि वै वशा जातानि विलिप्ती सूतवशावशा ताः प्रयच्छेद् ब्रह्मभ्यः सो नाप्रस्कः प्रजापतौ एतदवो ब्राह्मणाः विरिति मन्वीत याचितः वशाञ्चेदेन याचेयुर्या भीमादुषो गृहे देवा वशां पर्यावदन्ननो दादिति हीडिता
एताभिर्ऋग्भिर्वेदस्माद्वै देवावशां पर्यावदन्ननो दादिति हीडिताः एताभिर्ऋग्भिर्वेदं तस्माद्वै सपराभवद उतैनां भेदो न ददाद्वशामिन्द्रेण याचितः तस्मात् तं देवा आकसो वृश्चन्नहमुत्तरे ये वशाया अदानाय वदन्ति परिरापिणः इन्द्रस्य मन्यवे जाल्मा आवृश्चन्ते अदित्या ये गोपादिं पराणि याथाहुर्मा ददा इति रुद्रस्यास्तान्ते हेदिं परियन्ते अदित्या यदि हुता यद्यहुता मम च पच देवशाम् देवान् सब्राह्मणान् नृत्वा जिह्नो लोकान्निर्गच्छति श्रमेण तपसा सृष्टा ब्रह्मणा वित्तरते श्रिता सत्येनावृता श्रिया प्रावृता यशसा परीवृता स्वधया परिहिता श्रद्धया पर्यूढा दीक्षया गुप्ता यज्ञे प्रतिष्ठिता लोको निधनम् ब्रह्मपदवायं ब्राह्मणोऽधिपतिः तामाददानस्य ब्रह्मकवीञ्जीनतो ब्राह्मणं क्षत्रियस्य अपक्रामति सुनृता वीर्यां पुण्या लक्ष्मीः ओजश्चतेजश्च दशश्च बलं च वाचेन्द्रियं च श्रेष्ठ धर्मश्च ब्रह्मा च क्षत्रं च राष्ट्रं च विशश्च द्विषश्च यशश्च वर्चश्च द्रविणं च आयुश्च रूपं च नाम च कीर्तिश्च प्राणश्चापानश्च चक्षुश्च श्रोत्रं च पयश्च रसश्चान्नं चान्नादिं चर्तं च सत्यं चेष्टं च पूर्तं च प्रजा च पशवश्च तानि सर्वाण्यपक्रामन्ति ब्रह्मगवीमादानस्य जिनतो ब्राह्मणं क्षत्रियस्य सैषा भीमा ब्रह्मगवीयागवीषा साक्षात् कृत्या कूर्वाजमावृता सर्वाण्यस्यां घोराणि सर्वे च मृत्यवः सर्वाण्यस्यां क्रूराणि सर्वे च वृषभदाः सा ब्रह्मज्यं देवपीयं ब्रह्मगव्यादीयमाना मृत्योः पटवीष आद्यादि मे निःशतवधा हि सा ब्रह्मज्ञस्य क्षितिर्हि सा तस्माद्वै ब्राह्मणानां गौर्दूराधर्षा विजानता वज्रोधावन्ती वैश्वानर उद्वीता हेतिष्ठभानुत्खिदन्ती महादेवोपेक्षमाणा क्षुरपाभिरीक्षमाणा वाश्यमानाभिस्फूर्जति मृत्युर्हिं गृह्णवति यो उग्रो देवः पुच्छं पर्यस्यन्ति सर्वज्ञानिः कर्णौ वरीवर्जयन्ती राजयक्ष्मो मे हन्ति मे निर्दुह्यमाना शीर्षक्तिर्दुग्धा सेधिरुपतिष्ठन्तीमिथो योधः परामृष्टा शरव्या मुखेऽपि नह्यमानरतिर्हन्यमाना अघवीषा निपतन्ती तमो निपतिता अनुगच्छन्ती प्राणानुपदासयति ब्रह्मकवी ब्रह्मज्ञस्य वैरं विकृत्यमाना पौत्राद्यं विभाज्यमाना देवहेतिर्ह्रियमाणा वृद्धिर्हृता पाप्माधिधीयमाना पारुष्यमवधीयमाना विषं प्रयस्यन्ती तक्मा प्रयस्ता अघं पच्यमाना दुष्वप्न्यं पक्वा मूलबर्हाणि पर्याक्रियमाणा चिदिः पर्याकृता असंज्ञागन्धेन शुकुध्रियमाणाशी विष उद्धृता अभूतिरुपह्रियमाणा पराभूतिरुपहृता शर्वः क्रुद्धः पिष्यमाना शिमीदा पिषिता अवर्तिरश्यमाना निर्रीतिरसिता
शीतालोकाच्छीनत्य ब्रह्मगवी ब्रह्मज्यमस्माच्च मुष्माच्च तस्या आहनानं कृत्या मे निराशसानं वलगौपध्यम् अस्वगता परिणुता अग्निक्रव्याद्भूत्वा ब्रह्मगवी ब्रह्मज्यं प्रविश्याति सर्वास्यांगा पर्वा मूलानि वृष्टति छिनत्यस्य पितृबन्धुपरा भावयति मातृबन्धु विवाहं ज्ञातीन् सर्वान् भिक्षापयति ब्रह्मगवी ब्रह्मज्यस्य क्षत्रियेण पुनर्दीयमाना वास्तु मे नमः स्वागमप्राज सङ्करोत्यपरापरणो भवति क्षीयते य एवं विदुषो ब्राह्मणस्य क्षत्रियो गामादत्ते क्षिप्रं वै तस्याधाने गृध्रा कुर्वतैलवम् क्षिप्रं वै तस्याधानं परे नृत्यन्ति केशिनीराघ्नाना पाणिनो राशिर्वाणा पापमैलवम् क्षिप्रं वै तस्य वास्तुषु मृगाः कुर्वत ऐलवम् क्षिप्रं वै तस्य पृच्छन्ति यत्तदासीदन्नुतादिति छिन्द्याच्छिन्द्य प्रच्छिन्द्यपि क्षापय क्षापय आददानमाङ्गिरसि ब्रह्मज्यमुपदासय वैश्वदेवी ह्योच्यसे कृत्या कूर्वाजमावृता ओषन्ती समोषन्ती ब्रह्माणो वज्राः क्षुरपाविर्मृत्युर्भूत्वा विधावत्त्वम् आदत्से जिनतां वर्च इष्टं भूर्तं चाशिषः आदाय जीतं जीताय लोके मुष्मिं प्रयच्छसि अग्ने पदवीर्भाव ब्राह्मणस्याभिषस्त्या मे निःशारव्या भवाघातकविषा भव अग्ने प्रशिरोजहि ब्रह्मज्यस्य कृतागसौ देवपीयोरराधसः त्वया प्रमूर्णं मृदितमग्निरतः दुष्टितम् वृष्ट प्रवृष्ट संवृष्टदः प्रदः सन्दः ब्रह्मज्यं देव्यघ्न्य आमूलादनुसन्दः यथा याद्यमसाधनात् पापलोकान् पारावताः एवा त्वं देव्यघ्ने ब्रह्मज्यस्य कृतागसो देवपीयोरराधसः वज्रेण शतपर्वणा तीक्ष्णेन शुरवृष्टिना प्रस्कन्धान् प्रशिरोजहि लोमान्यस्य सञ्चिन्धि त्वचामस्य विवेष्टया मांसान्यस्य शादय स्नावान्यस्य संवृह अस्थीन्यस्य बीडयमज्जानामस्य निर्जहि सर्वास्याङ्गा पर्वाणि विश्रातय अग्निरेनं द्रव्या पृथिव्यानुदधामुदोषतो वायुरन्तरिक्षान्महतो वारिम्णः सूर्या एनं दिवः प्रणोदतान्योषतु हरिः ॐ।